श्रीगुरुभ्यो नमः। हरिः ओम्। प्राक्कक्षायां धर्म धर्मत्व अधर्मत्वयोः लक्षणं किं भवितुमर्हति इत्येवं मूले यद्विचारितं किञ्चित् लक्षणम् अव्याप्तमस्ति, किञ्चित् अतिव्याप्तमस्ति। अतः धर्मत्वाधर्मत्वयोः लक्षणं वक्तुं न शक्यते इति शङ्काग्रन्थः मूले प्राक्कक्षायां दृष्टः आसीत्। तस्य व्याख्यानमिदानीम् उच्यते। धर्माधर्मौ लक्षयितुं पृच्छति अथेति। पृच्छ्यते इति शेषः। अथ किन्नाम धर्मत्वम् अधर्मत्वं वा इति पृच्छ्यते इति विचार्यते इत्येवं। धर्माधर्मौ लक्षयितुम् अग्रे गत्वा धर्माधर्मयोर्लक्षणम् उच्यते स्वयं ग्रन्थकारेण। शङ्कामुखेन तत्सर्वं निरूप्य लक्षणादिकमुच्यते इत्येवं। विहितेति विहितक्रियात्वमित्यत्र सोमेन यजेत इति श्रुतिविहिता यागक्रिया तत्त्वं। तत्र सोमेन यजेत इत्यस्मिन् स्थले सोमेन यजेत इत्यादि विधिना विहिताया क्रिया यागक्रिया तत्त्वं तादृशयागक्रियात्वमेव धर्मत्वं भवति। विहितक्रियात्वमित्यस्य विधानं केन इत्यंशः अत्र दर्शितः। सोमेन यजेत इत्यनेन विधानमस्ति इत्येवम्। एवं नकलञ्जं भक्षयेदित्यनेन भक्षणक्रिया निषिद्ध तत्त्वं निषिद्धक्रियात्वम् अधर्मत्वम् इति लक्षणं तत्र उच्यते। केन निषेधः इति चेत् नकलञ्जं भक्षयेदिति निषेधः अस्ति। निषेधविषयीभूता क्रिया भक्षणक्रिया तद्विषयत्वं तादृश तत्त्वं भक्षणक्रियायामस्ति इति कृत्वा भक्षणक्रियायाः अधर्मत्वं वक्तुं शक्यते इत्येवं। तत् धर्मत्वम् अधर्मत्वञ्च। तत्र तत् शब्दः अस्ति निषिद्धक्रियात्वं वा तत् इति तत् शब्दः अस्ति। तच्छब्दः न किं ग्राह्यमिति चेत् धर्मत्वम् अधर्मत्वं वा ग्राह्यम् इत्येवं। तद्दूषयति। इदं यद् मतमुक्तं विहितक्रियात्वं धर्मत्वं निषिद्धक्रियात्वम् अधर्मत्वम् इति यल्लक्षणं तद्दूषयति विहितनिषिद्धद्रव्यादाविति। दध्नेन्द्रियकामस्य इत्यादिना विहिते दध्यादिके द्रव्ये बर्हिषि रजतं न देयम् इत्यादिना निषिद्धे रजतादिद्रव्ये च इत्यर्थः। विहितनिषिद्धद्रव्यादौ दधिरूपद्रव्यस्य विधानमस्ति। दध्नेन्द्रियकामस्य इत्यादिना विधानमस्ति। अतः विहिते दध्यादिके द्रव्ये निषेधः बर्हिषि रजतं न देयमिति द्रव्यस्य निषेधः अस्ति। इत्यादिना निषिद्धे रजतादिद्रव्ये अव्याप्तमस्ति इत्येवम्। आदिना गुणादीनां ग्रहणं विहितनिषिद्धद्रव्यादौ इत्यस्ति। आदिशब्देन गुणस्य अत्र ग्रहणं कर्तव्यम्। अरुणया पिङ्गाक्षी इत्यत्र गुणः विहितः अस्ति। गुणस्य धर्मत्वम् इष्यते इत्येवं। तदनापत्तेः इति धर्मत्वाधर्मत्व अनापत्तेरित्यर्थः। अत्र विहितनिषिद्धद्रव्यादौ तदनापत्तेः धर्मत्व अधर्मत्व अनापत्तेः। नाम धर्मत्वम् अधर्मत्वम् अव्याप्तं भवति। अस्तु अव्याप्तं भवतु इति न चेष्टापत्तिः। द्रव्यक्रियागुणादीनां धर्मत्वं स्थापयिष्यते इति वार्तिकविरोधात्। द्रव्यक्रियागुणादीनां सर्वेषां धर्मत्वं व्यवस्थाप्यते इत्येवं यद्वार्तिकं पूर्वं निरूपितं तेन वार्तिकेन सह विरोधः स्यात् द्रव्येषु अव्याप्तिरस्ति चेत् इत्येवं। तथात्वे इन्द्रियकामाद्यधिकरणादु इति ग्रन्थः। तत्र तथात्वे इत्युच्यते तत्र धर्मत्वाधर्मत्वाभावे तत्र द्रव्यादिषु धर्मत्वाधर्मत्व अनङ्गीकारे इत्यर्थः। फलार्थेति फलार्थ गुणाद्यनुष्ठातॄणाम् इत्येवं। फलार्थगुणाद्यनुष्ठातॄणाम् इत्यस्ति तस्य उच्यते। फलोद्देशेन विहितानां गुणानां दधि गोदोहनादीनाम् अनुष्ठातॄणाम् इत्यर्थः। फलोद्देशेन गुणः विहितः। यथा दध्नेन्द्रियकामस्य जुहजादित्यत्र इन्द्रियरूपफलोद्देशेन दधि विहितम्। एवञ्च गोदोहनेन पशुकामस्य प्रणयेदित्यस्मिन् स्थले
गोदोहनरूपं द्रव्यं पशुरूपफलोद्देशेन विहितमस्ति इत्येवं। तादृशद्रव्य अनुष्ठातॄणां द्रव्यस्य अनुष्ठानं यैः क्रियते तेषाम् इत्यर्थः। रजतादीति रजताद्यनुष्ठातॄणाम् इत्यस्ति तत्र उच्यते। बर्हिषि रजतं नदेयम् इति श्रुतिः। अत्र इति श्रुतिर्नाम निषेधः, वेदे तथा निषेधः अस्ति, बर्हिषि रजतं नदेयम् इति। अत्र स्थितिः उच्यते। अत्र च यथाश्रद्धं दक्षिणां ददातीति विधिप्राप्ते यज्ञसम्बन्धिदक्षिणादाने दक्षिणात्वेन प्राप्तरजतकरणत्वं क्रतुवैगुण्यजनकम् इत्याक्षिप्यते। होमे दधिकरणत्वस्य इन्द्रियफलजनकत्ववत्। तेन दध्यादौ धर्मत्वव्यवहारात् रजतादिद्रव्ये अधर्मत्वव्यवहारः इत्येवम्। तेन दध्यादौ धर्मत्वव्यवहारवत् रजतादिद्रव्ये अधर्मत्वव्यवहारः। एवमस्ति। यज्ञाद्यनुष्ठानकाले यथाश्रद्धं दक्षिणां ददाति इति सामान्यतः विधिः कश्चन अस्ति। स्वस्य श्रद्धाम् आश्रित्य, श्रद्धाम् अनतिलङ्घ्य दक्षिणायाः दानं दातव्यं, दक्षिणायाः दानं कर्तव्यम् इत्येवं विधेः सामान्यतः अर्थः इति। तादृशयज्ञसम्बन्धिदक्षिणादाने अनेन विधिना प्राप्तं यद्यज्ञसम्बन्धिदक्षिणादानं तत्र दक्षिणात्वेन रजतकरणत्वं। कदाचित् यथाश्रद्धमित्यादि वचनमनुसृत्य स्वस्य निकटे रजतमस्ति चेत् रजतदानेपि कदाचित् पुरुषः प्रवर्तेत। तदेव उक्तं प्राप्तरजतकरणत्वं। रजतस्यापि दानादौ यत् करणत्वं प्राप्तं तत् क्रतुवैगुण्यजनकमित्याक्षिप्यते। एतादृशकरणीभूतं यद् रजतं, दानकरणीभूतं रजतं क्रतुवैगुण्यसम्पादकम् इत्येवम् आक्षिप्यते। केन वा निषेधेन इति चेत् बर्हिषि रजतं न देयम् इत्येवं निषेधः अस्ति इति कृत्वा। यथा होमे दधिकरणत्वस्य इन्द्रियफलजनकत्ववत्। यथा दध्रेन्द्रियकामस्य इत्यस्मिन् स्थले दधिकरणत्वस्य इन्द्रियफलजनकत्वं यथा उच्यते तद्वदत्र रजतं क्रतुवैगुण्यजनकम् इत्येवम् आक्षिप्यते। तेन दध्यादौ धर्मत्वव्यवहारवत् रजतादिद्रव्ये अधर्मत्वव्यवहारः। दध्यादिषु अयं धर्मः इति यथा व्यवहारः अस्ति तद्वद् रजतादिद्रव्ये अधर्मत्वव्यवहारोऽपि अस्त्येव। निषिद्धक्रियात्वमधर्मत्वमिति लक्षणम् अत्र अव्याप्तं स्यात्। अत्र रजते निषिद्धक्रियात्वमधर्मत्वम् इति यद् लक्षणम्, अधर्मत्वस्य निषिद्धक्रियात्वम् इति यद् लक्षणं तद् रजते अत्र अव्याप्तं भवति इति। तथा च तदनुष्ठातरि धार्मिकः अधार्मिकः इति व्यवहार अभावप्रसङ्गः इति भावः। तदनुष्ठानकर्तरि तद् नाम दध्याद्यनुष्ठानकर्तरि धार्मिकः इति व्यवहारः न स्यात्। रजतदानकर्तरि तादृशरजताद्य अनुष्ठानकर्तरि अधार्मिकः इति व्यवहारो न स्यात्। अतः तादृशव्यवहार अभावप्रसङ्गः इत्येवं व्यवहारो न स्यादित्येवम्। तत्र धार्मिकः अधार्मिकः इति मूले अस्ति। तत्सम्बन्धित्वेन निरूपणं क्रियते। धार्मिकः इति कथं निष्पन्नः शब्दः। धार्मिकः इति धर्मञ्चरति इति धार्मिकः, धर्मञ्चरति इति ठक्। धर्मञ्चरति इति विग्रहः, तेन धार्मिक इति शब्दस्य धर्मञ्चरति इत्येव सूत्रं, तेन सूत्रेण ठक् प्रत्ययः, धर्मशब्दादनन्तरं ठक् प्रत्ययः भवति। अधार्मिकः इति धर्मञ्चरति इति धार्मिकः, धर्मञ्चरति इति धार्मिकः, न धार्मिकः अधार्मिकः इत्येवम् एव अत्र विग्रहः वक्तव्यः। अधार्मिकः इत्यस्मिन् स्थले धर्मञ्चरति इति विग्रहेण धार्मिकशब्दं निष्पाद्य न धार्मिकः अधार्मिकः इत्येव तत्र विग्रहः वक्तव्यो भविष्यति। अधर्मञ्चरति इति यदि विग्रहः स्वीक्रियते तर्हि आधर्मिकः इति स्यात् रूपम्। अधर्मञ्चरति इति विग्रहः वक्तुं न शक्यते। आधर्मिकः इत्येवं तत्र ठक् प्रत्यये क्रियमाणे आदिवृद्ध्या आधर्मिकः इति स्यात्। अतः अधर्मञ्चरति इति विग्रहः न ग्राह्यः इत्येवम्।
शास्त्रकृद्व्यवहारोऽपि विरुध्यते इत्याह इन्द्रियकामेति। तत्र इन्द्रियकामाद्यधिकरणादौ शास्त्रसङ्गत्यनापत्तेश्च इत्यस्ति, तस्य अवतरणिका उच्यते। एवं शास्त्रकृद्व्यवहारः यः अस्ति सोऽपि विरुध्यते, यतोहि इन्द्रियकामाद्यधिकरणस्य शास्त्रीयसङ्गतिर्न स्यादित्येवम्। द्वितीयाध्याये द्वितीयपादे एकादशम् इन्द्रियकामाधिकरणम्। स्पष्टमेव, द्वितीयाध्यायस्य द्वितीयपादस्य एकादशम् अधिकरणम् इन्द्रियकामाधिकरणम्। तत्र द्रव्यस्य धर्मत्वं प्रतिपादितं। दधिरूपद्रव्यस्य फलजनकत्वादेव धर्मत्वम् उक्तमस्ति। आदिपदेन अरुणाधिकरणादेर्ग्रहणम्। अत्र इन्द्रियकामाद्यधिकरणादौ इत्येवम् आदिशब्दः अस्ति। आदिशब्देन किं ग्राह्यमिति चेत् अरुणाधिकरणं स्वीकर्तुं शक्यते। कथं? तत्र गुणादेस्तत्त्वं प्रतिपादितं। तत्र अरुणाधिकरणे गुणादेः आरुण्यरूपगुणस्य, अरुणया पिङ्गाक्षि इति आरुण्यरूपगुणस्य तत्त्वं प्रतिपादितं, धर्मत्वं प्रतिपादितमस्ति। तादृश अधिकरणानां शास्त्रसङ्गतिर्न स्यात् एव। निरुक्तधर्मलक्षणाश्रयणे दध्यादीनाम् अक्रियात्वात् तत्र धर्मविचारपरशास्त्रसङ्गतेः अनापत्तिरित्यर्थः। निरुक्तधर्मलक्षणं विहितक्रियात्वमिति, तत् यदि स्वीक्रियते धर्मलक्षणत्वेन, तर्हि दध्यादीनां क्रियात्वमिति विशेष्यदलं नास्ति इति कृत्वा तत्र धर्मत्वं न स्यात्। तथा सति धर्मविचारपरं यत् शास्त्रं, मीमांसाशास्त्रं, तत्र दधि विधायक अधिकरणस्य किं न स्यात्, शास्त्रसङ्गतिर्न स्यादित्येवम् आपादनं दत्तं। दोषान्तरमाह तस्येति द्रव्यादेरित्यर्थः। अग्रे तस्य धर्मत्वाभावे तज्जन्य अदृष्टस्य इत्यग्रे ग्रन्थः अस्ति। तस्य द्रव्यादेः प्रकारान्तरं निराकरोति। नापि इति नापि क्रियात्वरहितं तत् इत्यग्रे अस्ति। तत्र प्रकारान्तरं नाम लक्षणान्तरं, लक्षणान्तरस्य निराकरणमत्र क्रियमाणमस्ति। क्रियात्वेति वेदविहितत्वं धर्मत्वं तन्निषिद्धत्वम् अधर्मत्वम् इत्येव भवतु इत्येवम् अग्रिमा कोटिः। विहितत्वं धर्मत्वं, वेदविहितत्वं धर्मत्वं तन्निषिद्धत्वम् अधर्मत्वम् इति क्रियात्वं निष्कास्य धर्माधर्मयोः लक्षणं प्रतिपाद्यते। अतः न कोऽपि दोषः इति भावः। पूर्वोक्त अव्याप्तिर्नास्ति, यतोहि क्रियात्वम् इति विशेषदलं निष्कासितमस्ति इति। तत्काले दूषणान्तरमुच्यते विवाहार्थेति। नानृतं वदेदिति श्रुतिः अनृतवदनस्य अनिष्टसाधनत्वम् अवगमयति। विवाहे अनृतं वदेदिति वचनं विवाहसङ्घटनाय अनृतं बोधयति। तत्रेत्यर्थः। विवाहार्थ अनृतवदनादौ इत्येवमस्ति ग्रन्थः मूले। तत्र नानृतं वदेदिति अनृतवदनस्य निषेधः अस्ति। श्रुतिः अनृतवदनस्य अनिष्टसाधनत्वम् अवगमयति। निषेधः अस्ति इति कृत्वा अनृतवदनं क्रियते चेत् अनिष्टं किञ्चित् जायते इत्येवं निषेधेन बोधितमस्ति। पुनः विवाहे अनृतं वदेदित्यस्ति। विवाहकाले अनृतमुक्त्वापि विवाहः अनुष्ठातुं शक्यते इत्यभिप्रायेण विवाहे अनृतं वदेदिति वचनमस्ति। तादृशवचने विवाहसङ्घटनाय, सङ्घटनार्थं, विवाह अनुष्ठाननिष्पत्त्यर्थं, विवाहनिष्पत्त्यर्थम् अनृतं वक्तुं शक्यते इति बोधयति। तादृशस्थले विवाहे अनृतं वदेदिति वचनस्थले इत्यर्थः। आदिना न दीक्षितस्यान्नमश्नीयादिति निषेधोत्तरं पठितेन वपायां हुतायां दीक्षितस्यान्नमश्नीयात् इति वचनेन बोधितस्य वपाहोमोत्तरदीक्षितान्नभोजनस्य ग्रहणम्। अत्र आदिशब्दः अस्ति। विवाहार्थ अनृतवदनादौ इत्यादिशब्दः अस्ति। आदिशब्देन किङ्ग्राह्यमिति अत्र निरूपितं। न दीक्षितस्यान्नमश्नीयादिति निषेधः अस्ति। ज्योतिष्टोमप्रकरणे यः दीक्षितः, दीक्षणीयेष्ट्यादिभिः संस्कृतः अस्ति, यः दीक्षितः, तस्य अन्नं न अश्नीयात्, तस्य अन्नस्य भोजनं न कर्तव्यम् इति निषेधः अस्ति। तादृशनिषेधोत्तरम् अन्यत् किञ्चित् वाक्यं पठितं स्थलान्तरे। वपायां हुतायां दीक्षितस्यान्नमश्नीयात्। अग्निशोमीय पशुयागः, तस्य वपाहोमः भविष्यति चतुर्थे दिने।
तदुत्तरकाले दीक्षितस्य यदन्नं तद् भोक्तुं शक्यते इत्येवं हुतायां वपायां दीक्षितस्यान्नमश्नीयादिति वचनमस्ति। तादृशवचनेन बोधितस्य वपाहोमोत्तरदीक्षितान्नभोजनस्य ग्रहणम्। यथा अत्र वचनं निषिद्धं विवाहकाले तु अनृतं वक्तुं शक्यते इति यदुच्यते तद्वत् दीक्षितान्नभक्षणं निषिद्धं वपाहोमोत्तरकाले तु तद् भोक्तुं शक्यते इत्येवम् अत्र यद्विधानमस्ति तादृशभोजनस्यापि आदिशब्देन ग्रहणं कर्तुं शक्यते। अभ्युनज्ञाविधिविषयीभूत इति मूले अस्ति तत्र अभ्युनज्ञाविधिः इति प्रमाणान्तरप्रतिपन्न अनिष्टसाधनत्वस्य तदभाव अवधारणमात्रफलकविधिः अभ्युनज्ञाविधिः इत्येवम्। अभ्युनज्ञाविधेः स्वरूपमुक्तं प्रमाणान्तरेण अनिष्टसाधनत्वम् अवधारितमस्ति। तादृश अनिष्टसाधनत्वं यत् पूर्वं प्रमाणान्तरेण अवधारितं तदभाव अवधारणमात्रफलकः। अनिष्टसाधनत्वं यत् पूर्वमवधारितं तत् स्थितिविशेषे न भवति। अनिष्टसाधनत्वं स्थितिविशेषे नास्ति, कालविशेषे नास्ति इति तदभाव अवधारणमात्रं फलं यस्य विधेः सः विधिरभ्युनज्ञाविधिर्भवति इति तदत्र निरूप्यते। नानृतं वदेत् न दीक्षितस्यान्नम् इत्येताभ्याम् अनृतवदनदीक्षितान्नभोजनयोः अनिष्टसाधनत्वं प्रतिपाद्यते। नानृतं वदेदित्यनेन निषेधेन अनृतवदने अनिष्टसाधनत्वं प्रतिपादितमस्ति। न दीक्षितस्यान्नमश्नीयादित्यत्र दीक्षितान्नभोजनस्यापि द्वितीयनिषेधेन अनिष्टसाधनत्वम् अवधारितमस्ति इति। तत्र विवाहार्थ अनृतवदन वपाहोमोत्तरदीक्षितान्नभोजनविधिना अभ्युनज्ञाविधिना अनिष्टसाधनत्वाभावमात्रमाक्षिप्यते न त्विष्टसाधनत्वम्। विवाहे अनृतं वदेदिति यः विधिरस्ति अभ्युनज्ञाविधिः तादृशविवाहार्थ अनृतवदनं वपाहोमोत्तरदीक्षितान्नभोजनं नाम हुतायां वपायां दीक्षितस्यान्नमश्नीयादित्येवम्। अतः वपाहोमोत्तरकालिकदीक्षितान्नभोजनविधिः यः वर्तते अभ्युनज्ञाविधिः तेन नानृतं वदेत् न दीक्षितस्यान्नमश्नीयादिति निषेधेन यदनिष्टसाधनत्वं पूर्वमवधारितं तदभावमात्रम् आक्षिप्यते। अभ्युनज्ञाविधिना अनिष्टसाधनत्वाभावः आक्षिप्यते न त्विष्टसाधनत्वम्। इष्टसाधनत्वबोधकत्वं नास्ति। विवाहकाले अनृतवदनम् इष्टसाधनमिति न विधिर्बोधयितुं प्रभवति। यतोहि इष्टसाधनत्वं लोकतः एव अनृतवदनस्य गृहीतमस्ति। दीक्षितान्नभोजनस्यापि इष्टसाधनत्वं तृप्त्यादिसाधनत्वं लोकतः एव ज्ञातमस्ति इति कृत्वा पुनः तद् बोधने विधेस्तात्पर्यं नास्ति, अपि तु पूर्वावधारित अनिष्टसाधनत्वस्य अभावमात्रं बोध्यते इत्येवम्। निरूपयिष्यते च इदं तृप्तिकामः कलञ्जं भक्षेदिति लौकिकवाक्यस्य निराकरणावसरे ग्रन्थकृतैव। अयं सर्वोऽपि अभ्युनज्ञाविधिना अनिष्टसाधनत्वाभावमात्रमाक्षिप्यते न त्विष्टसाधनत्वम् इत्याद्यंशः द्वितीयविधिवादे तृप्तिकामः कलञ्जं भक्षयेत् इति किञ्चित् लौकिकं वाक्यमादाय तस्य प्रामाण्यमस्ति न वा इति विचारे क्रियमाणे प्रामाण्यनिराकरणनिरूपणकाले ग्रन्थकारः स्वयं मुह्यति। एवञ्च विवाहार्थ अनृतवदन वपाहोमोत्तरदीक्षितान्नभोजनादीनां न धर्मत्वं नाप्यधर्मत्वम् इति सिद्धान्तः। विवाहार्थ अनृतवदने धर्मत्वमपि नास्ति अधर्मत्वमपि नास्ति। वपाहोमोत्तरदीक्षितान्नभोजनेपि धर्मत्वमपि नास्ति अधर्मत्वमपि नास्ति। अयं सिद्धान्तः। परन्तु वेदविहितत्वं धर्मत्वमित्युक्ते तेषामपि धर्मत्वापत्तिरिति भावः। लक्षणमिदानीं क्रियात्वन्निष्कास्य वेदविहितत्वम् इत्येव धर्मस्य लक्षणं यदि तथा निरूपणं क्रियते चेत् वेदविहितत्वं धर्मत्वमित्युक्ते तेषामपि विवाहार्थ अनृतवदनस्य वपाहोमोत्तरदीक्षितान्नभोजनस्य च धर्मत्वम् आपद्येत इति धर्मलक्षणस्य अत्र अतिव्याप्तिः तदाह धर्मत्वापत्तेरिति। षोडशिग्रहणे अधर्मलक्षणम् अतिव्याप्तम् इत्याह षोडशिग्रहणस्य इति तत्र षोडशी नातिरात्रे षोडशीं गृह्णाति इति निषेधः अस्ति। अधर्मत्वापत्तेरिति
नातिरात्रे षोडशिनं गृह्णाति इति वेदनिषिद्धत्वात् तत्त्वापत्तिः अधर्मत्वम् आपद्येत। निषिद्धत्वम् अधर्मस्य लक्षणमिति अस्ति द्वितीयम् अधर्मस्य क्रियात्वं निष्कास्य अधर्मस्य लक्षणमुक्तं तथा एतद् लक्षणं यदि पुरस्क्रियते तर्हि नातिरात्रे षोडशिनं गृह्णाति इत्यत्र षोडशिग्रहणस्य निषेधः अस्ति इति कृत्वा निषिद्धत्वादेव षोडशिग्रहणे अधर्मलक्षणम् अतिव्याप्तं भवति इत्यभिप्रायः। इत्येवम् अत्र धर्माधर्मलक्षणयोः निरूपणं कर्तुं न शक्यते इत्येतावता ग्रन्थेन अत्र निरूपितम्। अग्रे पुनः पूर्वोक्त आक्षेपनिरासमुखेन धर्माधर्मयोर्लक्षणकथनं यत्पूर्वम् आक्षिप्तं धर्माधर्मयोः लक्षणं वक्तुं न शक्यते, किञ्चित् अव्याप्तं भवति, किञ्चित् अतिव्याप्तं भवति इत्येवं यदुक्तं तत्सर्वं निराकृत्य धर्माधर्मयोर्लक्षणम् एवं रीत्या वक्तुं शक्यते इत्यग्रे निरूप्यते। न पूर्वम् इति चेदिति स्थगितमासीत्। इति चेन्न वेदबोधितश्रेयस्साधनताकत्वं धर्मत्वं तद्बोधित अनिष्टसाधनताकत्वम् अधर्मत्वम् इत्येव तल्लक्षणोपपत्तेः। वेदबोधिता या श्रेयस्साधनता तदाश्रयत्वमेव धर्मत्वं। वेदेन यत् श्रेयस्साधनत्वं यत्र बोधितं सः धर्मः इति वक्तुं शक्यते इति लक्षणं धर्मस्य कृतं। तद्बोधित अनिष्टसाधनताकत्वम् अधर्मत्वं। तत् नाम वेदः वेदबोधितं यदनिष्टसाधनत्वं वेदेन अनिष्टसाधनत्वं यत्र बोधितं सः अधर्मः इत्येव तल्लक्षणोपपत्तेः। धर्माधर्मयोः लक्षणमेवं रीत्या कर्तुं शक्यते। ज्योतिष्टोमकलञ्जभक्षणादीनां हि इष्टानिष्टसाधनता वेदबोधिता इति तत्र लक्षणसमन्वयः। ज्योतिष्टोमेन स्वर्गकामो यजेते इति विधिः इति वेदः। वेदेन ज्योतिष्टोमयागे श्रेयस्साधनत्वं स्वर्गादिसाधनत्वं बोधितमस्ति इति कृत्वा ज्योतिष्टोमे धर्मलक्षणस्य समन्वयः अधर्मलक्षणस्य समन्वयः अग्रे कलञ्जभक्षणे निरूप्यते। न कलञ्जं भक्षयेदिति निषेधः। तादृशवेदः निषेधात्मकः यः वेदः तद्बोधित अनिष्टसाधनत्वं कलञ्जभक्षणस्य अस्ति। निषेधानुरोधेन कलञ्जभक्षणे अनिष्टसाधनत्वम् अनुमितमस्ति। वेदेन निषेधेन बोधितमनिष्टसाधनत्वं कलञ्जभक्षणे अस्ति इति कृत्वा कलञ्जभक्षणस्य अधर्मत्वम् इत्येवम् इति। इष्टसाधनता अनिष्टसाधनता ज्योतिष्टोमकलञ्जभक्षणादौ यथाक्रमं वेदेन बोधितमस्ति इति कृत्वा तत्र लक्षणसमन्वयः भवितुमर्हति। अत्र वेदबोधितत्वं ब्रह्मस्वर्गनरकादावपीति उत्तरदलं दलसार्थक्यमुच्यते। वेदबोधितत्वमित्येव धर्मस्य लक्षणं भवतु इति चेत् वेदबोधितत्वं ब्रह्मण्यप्यस्ति उपनिषदि ब्रह्मणः निरूपणमस्ति इति कृत्वा उपनिषद्रूपवेदबोधितत्वं ब्रह्मण्यस्ति। स्वर्गे च वर्तते स्वर्गकामः इत्येवं वेदः अस्ति चेत् तत्र स्वर्गोऽपि वेदेन बोधितः एव अस्ति, वेदजन्यज्ञानविषयः एव अस्ति। अतः नरकादावपि वेदबोधितत्वं नरकेऽप्यस्ति इति कृत्वा तत्र धर्मत्वं स्यात्। अतः किं दीयते श्रेयस्साधनत्वम् इत्येवं दीयते। अत्र यथाक्रमं योजयितुं शक्यते। धर्मलक्षणस्य ब्रह्मणि स्वर्गे च अतिव्याप्तिः अधर्मलक्षणस्य नरके अतिव्याप्तिः इत्येवं वक्तुं शक्यते। अथवा प्रथमदलस्यैव सर्वेषां दलानां त्रिष्वपि द्वयोः अपि लक्षणयोः श्रेयस्साधनताकत्वम् अनिष्टसाधनताकत्वम् इति उत्तरदलं यदि निष्कास्यते तर्हि द्वयोः अपि लक्षणयोः ब्रह्मणि स्वर्गे नरके च अतिव्याप्तिरस्ति इत्यपि वक्तुं शक्यते। अतः उत्तरदलं देयम्। उत्तरदलमित्यत्र धर्मलक्षणे श्रेयस्साधनत्वमिति अधर्मलक्षणे अनिष्टसाधनत्वम् इत्येवम्। तत्र ब्रह्मणि श्रेयस्साधनत्वं नास्ति। स्वर्गः स्वयं श्रेयस्स्वरूपः अस्ति। पुनः श्रेयस्साधनत्वं स्वर्गस्य नास्ति। नरकस्य अनिष्टसाधनत्वं नास्ति, नरकमे अनिष्टरूपमस्ति इति कृत्वा अतः अत्र उत्तरदलेन एतेषु अतिव्याप्तिर्वार्यते। अन्नविषभक्षणादेः इष्टानिष्टसाधनत्वेपि तस्य वेदबोधितत्वाभावादाद्यं। वेदबोधितत्वमिति किमर्थम् इति उच्यते।
श्रेयस्साधनत्वमित्येव भवतु धर्मस्य लक्षणम् इति चेत् अन्नभक्षणस्य श्रेयस्साधनत्वमस्ति। तृप्तिरूपश्रेयस्साधनत्वम् अन्नभक्षणस्य अस्ति। अनिष्टसाधनत्वं विषभक्षणस्य वर्तते। विषं भक्षयामश्चेत् मरणं भवति इत्येवम्। अनिष्टं मरणं तत्साधनत्वं विषभक्षणस्य अस्ति इति। अतः अन्नविषभक्षणादेः यथाक्रमम् इष्टानिष्टसाधनत्वमस्ति इति। तत्र अन्नभक्षणे धर्मलक्षणस्य अतिव्याप्तिः, विषभक्षणे अधर्मलक्षणस्य च अतिव्याप्तिर्भवति इति। तद्वारणार्थं वेदबोधितत्वमिति प्रथमं दलं दीयते। भक्षणे वा विषभक्षणे वा वेदबोधितत्वं नास्ति इति कृत्वा अतिव्याप्तेः वारणं कर्तुं शक्यते इत्येवं सदलतृप्त्यं ससमन्वयं धर्म अधर्मयोः लक्षणम् अत्र निरूपितमस्ति। अस्य व्याख्यानम् इदानीमुच्यते वेदबोधितेति। वेदबोधिता श्रेयस्साधनता यस्य तद्भावः। वेदबोधित या श्रेयस्साधनता, वेदबोधिता श्रेयस्साधनता यस्य सः वेदबोधितश्रेयस्साधनता कः, तद्भावः वेदबोधितश्रेयस्साधनता तत्त्वम् इत्येवम्। अत्र वेदपदेन पारायणविधौ इव मन्त्रब्राह्मणग्रन्थस्य न ग्रहणं सम्भवापत्तेः। अत्र वेदबोधितमित्यत्र वेदशब्देन किं ग्राह्यम् इत्येवं विचारः क्रियते। पारायणविधौ यथा मन्त्रब्राह्मणात्मकः ग्रन्थः वेदशब्देन विवक्षितः, वेदस्य पारायणं ब्रह्मयज्ञादिषु वेदस्य यत् पारायणं विहितमस्ति, तादृशब्रह्मयज्ञादौ वेदपारायणविधौ वेदशब्देन किं स्वीक्रियते इति चेत् मन्त्रब्राह्मणात्मकः ग्रन्थः, समग्रः ग्रन्थः स्वीक्रियते। तदत्र स्वीकर्तुं न शक्यते, असम्भवापत्तेः। किमर्थं? तेन कस्यापि यागादेः श्रेयस्साधनत्व अबोधात्। समग्रेण मन्त्रब्राह्मणात्मकेन वेदेन एकस्यापि यागस्य श्रेयस्साधनत्वं न बोधितं। समग्रेण वेदेन तु न बोधितम्। अतः तेन कस्यापि यागादे श्रेयस्साधनत्व अबोधनात्। अस्तु वेदघटकीभूतं यद्वाक्यं, मन्त्रब्राह्मणात्मकः यः वेदः, तद् घटकीभूतं किञ्चित् वाक्यम् अपि वेद इति शब्देन स्वीक्रियते इति भवतु। नापि तदन्तर्गतवाक्यानां ग्रहणं, मन्त्रब्राह्मणात्मकवेदान्तर्गतं यत्किञ्चित् वाक्यं, अस्य वाक्यस्य वेदशब्देन अत्र ग्रहणं क्रियते। तत्काले असम्भवः इति नास्ति। किमर्थं? यजेतस्वर्गकामः इति वेदघटकीभूतं वाक्यं, तेन वाक्येन यागस्य श्रेयस्साधनत्वं बोध्यते इति कृत्वा असम्भवः नास्ति चेदपि लिङ्गादिकल्प्यश्रुतिवाक्यप्रतिपाद्ये धर्मत्व अनापत्तेः। तत्र मन्त्रब्राह्मणात्मकः यः क्लिप्तः वेदः, तादृशक्लुप्तवेदघटकीभूतस्य वाक्यस्य ग्रहणे क्रियमाणे ज्योतिष्टोमादीनां धर्मत्वम् उपपादयितुं शक्यते चेदपि लिङ्गादिना कल्प्याय श्रुतिर्वर्तते, कल्प्यं यत् श्रुतिवाक्यं वर्तते। यथा बर्हिर्देवसदनन्दामीत्यत्र बर्हिर्देवसदनन्दामीत्यनेन मन्त्रेण बर्हिषश्छेदनं भावयेत् इत्येवं लिङ्गेन काचन श्रुतिः कल्प्यते। तादृशलिङ्गादिकल्प्यं यत् श्रुतिवाक्यमस्ति तत् प्रतिपाद्यं यत्, तस्य तादृशप्रतिपाद्यः अस्ति प्रकृते मन्त्रः, अनेन मन्त्रेण बर्हिश्छेदनं भावयेत् इत्येवं। तादृशमन्त्रस्य धर्मत्वानापत्तेः, धर्मत्वं न स्यात्। यतोहि इदं यत् कल्पितं वेदवाक्यं तत् क्लिप्तमन्त्रब्राह्मणात्मकवेदवाक्यघटकं नास्ति इत्येतदर्थम् अत्र वेदशब्देन तस्य ग्रहणं कर्तुं न शक्यते इति कृत्वा तद्बोधितश्रेयस्साधनत्वं मन्त्रस्य अस्ति चेदपि वेदपदेन तस्य कल्पितस्य भागस्य ग्रहणं कर्तुं न शक्यते इत्यव्याप्तिः स्यात्। अतः अपौरुषेयवाक्यस्य ग्रहणम्, अपौरुषेयं वाक्यम् अत्र वेदशब्देन विवक्षितमस्ति इत्येवम्। अपौरुषेयवाक्यमित्यनेन लिङ्गादिकल्प्यवाक्यमपि स्वीकर्तुं शक्यते। इदञ्च अस्मदादिभिः उन्नीतं चेदपि अपौरुषेयमेव अस्ति, लिङ्गादिप्रमाणगम्यं तत्। एवञ्च क्लिप्तानां मन्त्रब्राह्मणानां घटकीभूतं यद्वाक्यं तदपि अत्र स्वीकर्तुं शक्यते।
धर्मलक्षणप्रतिपादकं पारमर्शं सूत्रं तथा च चोदनालक्षणोऽर्थो धर्मः इति सूत्रे चोदनाशब्देन प्रवर्तकत्वपर्याप्त्यधिकरण मन्त्र अर्थवादनामधेय उपेत विधिवाक्यानां ग्रहणं तेन सर्वोऽपि वेदश्चोदनापदेन गृह्यते इत्येवम्। उक्तांशे प्रमाणमपि प्रदर्शयति। धर्मलक्षणप्रतिपादकं यत् पारमर्शं सूत्रमस्ति, ऋषिणा प्रणीतं यत् पारमर्शं धर्मलक्षणप्रतिपादकं सूत्रं किं तत् इति चेत् तथा च चोदनालक्षणोऽर्थो धर्मः इति। इदमेव धर्मलक्षणप्रतिपादकं पारमर्शं सूत्रमस्ति, चोदनालक्षणोऽर्थो धर्मः इत्यस्मिन् सूत्रे चोदनाशब्देन प्रवर्तकत्वपर्याप्त्यधिकरण मन्त्रार्थवादनामधेय उपेत विधिवाक्यानां ग्रहणमस्ति। चोदना लक्षणं प्रमाणं यस्य सः अर्थः चोदनालक्षणः इत्येवम् अत्र विग्रहः अस्ति। अत्र चोदनाशब्देन किं स्वीक्रियते इति चेत् प्रवर्तकत्वपर्याप्त्यधिकरणं। प्रवर्तकत्वं वेदवाक्येषु अस्ति, तादृशप्रवर्तकत्वपर्याप्त्यधिकरणीभूतः यः मन्त्रः, अर्थवादः, नामधेयः इत्येतत् त्रितयोपेतः यः विधिः यच्च विधिवाक्यं तादृशविधिवाक्यानामेव अत्र ग्रहणम् इत्येवम्। तेन सर्वोऽपि वेदश्चोदनापदेन गृह्यते। अनेन प्रवर्तकत्वपर्याप्त्यधिकरणं मन्त्रार्थवादनामधेयोपेतः यः विधिः इत्यनेन सर्वोऽपि वेदः अत्र गृहीतः एव भवति इति। अतः सर्वोऽपि वेदश्चोदनापदेन गृह्यते। युक्तञ्च एतत् जिज्ञासासूत्रे धर्मप्रमाणमात्रस्य प्रतिज्ञातत्वात्। अतः अत्र तावत् सर्वोऽपि वेदः चोदनापदेन गृह्यते। चोदनालक्षणोऽर्थो धर्मः इत्यत्र धर्मलक्षणकाले सर्वोऽपि वेदः चोदनाशब्देन गृह्यते, तद् युज्यते। तो हि जिज्ञासासूत्रे धर्मप्रमाणमात्रं प्रतिज्ञातमस्ति। वेदोऽखिलो धर्ममूलम् इति गौतमस्मृतेश्च अखिलः वेदः धर्मं प्रति मूलम् इत्येव तत्र गौतमस्मृतिरपि वर्तते। अस्य अनेनापि ज्ञातुं शक्यते समग्रस्य वेदस्य धर्मं प्रति प्रामाण्यम् अस्ति इत्येवम्। तत्र अर्थः चोदनालक्षणोऽर्थो धर्मः इत्यत्र अर्थशब्दः अस्ति, तत्र विवरणं क्रियते। अर्थ्यते फलसाधनत्वेन प्रार्थ्यते यः सः अर्थः। यः अर्थ्यते इत्यस्य फलसाधनत्वेन प्रार्थ्यते, फलसाधनत्वेन उपादीयते, सः अर्थः भविष्यति। लक्षणशब्दः प्रमाणपरः। चोदनालक्षणः अर्थः इत्यत्र लक्षणशब्दः बहुव्रीहिघटकीभूतमिदुत्तरपदं तत् प्रमाणपरमस्ति। लक्षणशब्दः प्रमाणपरः। तथा च चोदनाप्रमाणकः अर्थः धर्मः इत्येवम्। चोदना नाम समग्रः वेदः, समग्रवेदप्रमाणकः अर्थः धर्मः। चोदना वेदप्रमाणक इष्टसाधनताकः इति सूत्राक्षरमर्यादालब्धम् अर्थमादाय प्रकृतलक्षणं कृतम्। तत्र सूत्रानुसारी इदं लक्षणमस्ति। खण्डदेवाचार्यैः पूज्यपादैः यद्लक्षणम् अभिहितं सम्प्रति वेदबोधितश्रेयस्साधनताकत्वमिति तत् सूत्रानुसारी एव लक्षणमस्ति। चोदनाप्रमाणक इष्टसाधनताकः इति सूत्राक्षरमर्यादालब्धः अयमर्थः। मर्यादानुरोधेनैव लब्धः अयमर्थः, तमर्थमादान एव प्रकृतलक्षणं कृतमस्ति। यद्यपि तत्र चोदनाशब्देन समग्रः वेदः स्वीक्रियते, प्रकृते अपौरुषेयवाक्यमित्येवं ग्राह्यमिति अत्र व्यवस्थापितमस्ति। पार्थसारथिमतानुयायिनस्तु चोदनाचोपदेशश्च विधिश्चैकार्थवाचनः इति वचनबलात् सूत्रे चोदनाशब्दः केवलविधिपरः इत्येवं व्याख्यानं कुर्वन्ति। तत्र चोदनाचोपदेशश्च विधिश्चैकार्थवाचनः इति श्लोकवार्तिकमस्ति। चोदना, उपदेशः, विधिः इत्येतेषाम् एकार्थवाचकत्वमस्ति। तर्हि चोदनाशब्दस्य विधिः इत्यर्थः लभ्यते वार्तिकानुरोधेन। तर्हि तद् वचनानुसारेण सूत्रे चोदनालक्षणोऽर्थो धर्मः इति सूत्रे यः चोदनाशब्दः अस्ति सः केवलविधिपरः इति पार्थसारथिमतानुयायिनः व्याख्यानं कुर्वन्ति। तत्र
एतैः उच्यते। तेन विधितात्पर्यविषयीभूत इष्टसाधनताकत्वं धर्मत्वम् इति सूत्रात् लभ्यते इत्यभिप्रयन्ति। तर्हि चोदनाशब्दस्य विधिः इत्यर्थः। तादृशविधितात्पर्यविषयीभूतं यदिष्टसाधनत्वं तदेव अत्र धर्मस्य लक्षणं भवितुमर्हति इति सूत्रात् अयमंशः लभ्यते। चोदनाशब्दस्य विधिपरत्वम् अङ्गीकृत्य एवं व्याख्यानं कुर्वन्ति इति ते तथा अभिप्रयन्ति। तन्न चारु एवं पार्थसारथिमतानुयायिनां यद् लक्षणमस्ति तन्न युज्यते। किमर्थम्? लौकिकचोदनाविषयीभूत इष्टसाधनताके भोजनादौ अतिव्याप्तेः। विधितात्पर्यविषयीभूत इष्टसाधनताकत्वं धर्मत्वमिति यदि उच्यते तर्हि लौकिकं किञ्चित् विधिवाक्यं ग्राह्यं यथा पुत्रस्य कृते माता वदति भवान् भोजनं करोतु इत्येवं रीत्या तादृशलौकिक काचन चोदना वर्तते, विधिर्वर्तते। तादृशविधिविषयीभूतं यदिष्टसाधनत्वम् अत्र भोजनं करोतु इति विधिरस्ति, तद्विषयीभूतमिष्टसाधनत्वं भोजनस्य अस्ति इति कृत्वा भोजनादौ अतिव्याप्तिः स्यात्। न च लौकिकलिङ्गादिप्रयोगे अज्ञातज्ञापकत्वाभावात् न विधित्वम् इति विधिपदेन तद्व्यावृत्तिरिति वाच्यम्। विधितात्पर्यविषयीभूतिष्टसाधनताकत्वमित्युच्यते चेत् भोजनादौ अतिव्याप्तिर्भवति लौकिकवाक्यमादाय इत्येवमुक्तम्। इयम् अतिव्याप्तिः वारयितुं शक्यते इति न च वाच्यमित्यत्र उच्यते। कथं? लौकिकलिङ्गादिप्रयोगे अज्ञातज्ञापकत्वं नास्ति। भवान् भोजनं करोतु इत्येवम् उच्यते चेदपि भोजनस्य तादृशविधिवशात् इष्टसाधनत्वम् अवगम्यते चेदपि इदमिष्टसाधनत्वं तृप्त्यादिरूप इष्टसाधनत्वं भोजनस्य लोकतः एव अवधारितमस्ति इति कृत्वा अस्य विधिवाक्यस्य अज्ञातज्ञापकत्वं वक्तुं न शक्यते। अतः अज्ञातज्ञापकत्वाभावादेव तस्य विधित्वमेव नास्ति इत्येवमपि वक्तुं शक्यते किल। अतः विधिपदेन तद्व्यावृत्तिः वक्तुं शक्यते। विधितात्पर्यविषयीभूतमित्यत्र अज्ञातज्ञापकः यः विधिः तत्तात्पर्यविषयीभूतमिष्टसाधनताकत्वमित्यर्थः विधिशब्दबलादेव लभ्यते। तेन लौकिकस्य विधिवाक्यस्य वारणं कर्तुं शक्यते। तेन भोजनादौ अतिव्याप्तेरपि वारणं भवति किल इति शङ्कायामुच्यते। तथापि मन्त्रार्थवादमूलक इष्टसाधनताबोधविषये अर्थवादानामेव प्रमाणत्वात् तन्मते तत्साधारणलक्षण अभावप्रसङ्गात् मन्त्रेण कदाचित् कश्चन अर्थः उन्नीयते, अर्थवादादिनापि कदाचित् कश्चन अर्थः उन्नीयते। यथा तेजो वै घृतम् इत्यत्र अर्थवादानुरोधेन पक्ताशर्कर उपदधाति इत्यत्र घृतमेव ग्राह्यम् इत्येवं निश्चयः भवति। तत्र घृतस्यैव अञ्जनसाधनत्वेन धर्मत्वम् अस्ति इति अर्थवादः एव तत्र प्रमाणम् इत्येवम्। कदाचित् मन्त्रानुरोधेन कश्चन अर्थः निश्चीयते, तत्रापि मन्त्रः एव प्रमाणं भवति इत्येवम्। अतः मन्त्र अर्थवादमूलक इष्टसाधनताबोधः यत्र भवति तादृशस्थले अर्थवादानेमेव प्रामाण्यम् अङ्गीक्रियते इति तन्मते तत्साधारणलक्षण अभावप्रसङ्गात्। अतः तादृशमन्त्र अर्थवादादिसाधारण नाम तत् स्वीकृत्य यत् धर्मत्वं वक्तव्यं तन्न निरूपितं स्यात्। ततस्तत् साधारण्यलाभाय वेदपदघटितमेव लक्षणं युक्तम्। मन्त्रार्थवादादिकल्प्यविधिस्थले कल्प्य धर्मस्थलेऽपि लक्षणं समन्वेत्वित्येतदर्थं वेदशब्दघटितमेव लक्षणं युक्तम् इत्येवम्। तदेतत् सर्वमभिप्रेत्य आह इत्येव तल्लक्षणोपपत्तेः इति। एव शब्देन विधिघटितलक्षणस्य व्यावृत्तिः। अत्र यद्यपि पार्थसारथिमिश्रैः विधिपद घटितं यद् लक्षणमुच्यते चेदपि अर्थवादादिना विधिः कश्चन कल्प्यते, मन्त्रादिना च विधिः कश्चन कल्प्यते। कल्प्य विध्यनुरोधेन समर्थयितुं तेषे अपि शक्यते। सामान्यतः अत्र सार्थक्यम् एवम् अभिप्रेरितमस्ति इति। अत्र इत्येव तल्लक्षणोपपत्तेः इत्यत्र एव शब्देन विधिघटितं यद् लक्षणं पार्थसारथिमत
अनुयायिनाम् अभिप्रेतमस्ति तस्य लक्षणस्य व्यावृत्तिः क्रियते इत्येवम्। लक्ष्ये लक्षणं योजयति ज्योतिष्टोमकलञ्जयति। अत्र मूले ज्योतिष्टोमकलञ्जभक्षणादीनामिति समन्वयपरः ग्रन्थः अस्ति। तदेव अत्र उच्यते। लक्षणसमन्वयः इति ज्योतिष्टोमे धर्मलक्षणस्य कलञ्जभक्षणे अधर्मलक्षणस्य च समन्वयः इत्यर्थः। यथा क्रमम् अन्वयः ज्योतिष्टोमे धर्मलक्षणस्य समन्वयः कलञ्जभक्षणे अधर्मलक्षणस्य समन्वयः। इष्टसाधनताकत्वेति दलस्य प्रयोजनं दर्शयति अत्रेति लक्षणे इत्यर्थः। अत्र वेदबोधितत्वम् इति यः ग्रन्थः सः इष्टसाधनत्वम् इति यद् उत्तरदलं तस्य सार्थक्यनिरूपणपरः अस्ति इत्येवम्। अत्र इति लक्षणे इत्यर्थः। उत्तरदलमिति ब्रह्मस्वर्गनरकादीनाम् इष्टानिष्टरूपत्वेन तत्साधनत्व अभावात् तत्र नातिव्याप्तिरित्यर्थः। उत्तरं दलम् इष्टसाधनत्वम् अनिष्टसाधनत्वमिति। तत्र ब्रह्मस्वर्गनरकादीनाम् इष्टत्वं वा अनिष्टत्वं वा अस्ति। ब्रह्मस्वर्गयोः इष्टत्वं नरकस्य अनिष्टत्वमेव अस्ति। इष्टसाधनत्वं नास्ति। स्वर्गस्य इष्टत्वमस्ति, इष्टसाधनत्वं नास्ति। नरकस्य अनिष्टत्वमस्ति, अनिष्टसाधनत्वं नास्ति। अतः इष्टानिष्टसाधनत्वमिति उत्तरदलेन तेषु या अतिव्याप्तिः प्रसक्ता सा वारयितुं शक्यते। वेदबोधितेति दलस्य सार्थक्यं दर्शयति अन्नविषभक्षणेति। अन्नविषभक्षणादेः इति ग्रन्थः प्रथमदलस्य सार्थक्यनिरूपणपरः अस्ति। तदेव अन्नविषभक्षणेति। आद्यमिति अन्नविषभक्षणादौ तृप्तिमरणरूप इष्टानिष्टसाधनत्वसत्त्वात् तत्र धर्मत्वाधर्मत्ववारणाय वेदबोधितेति प्रथमदलम्। अन्नभक्षणे तृप्तिरूप इष्टसाधनत्वमस्ति, विषभक्षणे मरणरूप अनिष्टसाधनत्वमस्ति इति कृत्वा तत्र धर्मत्वम् अधर्मत्वं स्यात् इति इष्टानिष्टसाधनत्वमित्येव धर्माधर्मयोर्लक्षणं क्रियते चेत् अतः वेदबोधितत्वमिति देयम्। तत्र वेदबोधिता श्रेयस्साधनता अन्नभक्षणे नास्ति, विषभक्षणे वेदबोधिता अनिष्टसाधनता नास्ति। लोकतः एव इष्टानिष्टसाधनत्वम् अन्नभक्षणे विषभक्षणे च अवधारितमस्ति इति कृत्वा वेदबोधितं तद् इष्टसाधनत्वम् अनिष्टसाधनत्वं वा तत्र नास्ति। तत्साधनत्वस्य लोकतः एव अवगतत्वात् न दोषः इति भावः। लोकतः एव अवधारणमस्ति, वेदेन तत्र न बोधितमस्ति इति तत्र अतिव्याप्तिरूपदोषो नास्ति। उत्तरदले प्रथमदलं निवेश्यते चेत् अतिव्याप्तिरूपदोषः तत्र वारितं भवति, दोषः वारितः भवति इत्येवम् अभिप्रायेण अत्र निरूपणमस्ति। इत्येवं धर्माधर्मयोः लक्षणम् अत्र प्रतिपादितं। वेदबोधितश्रेयस्साधनताकत्वं धर्मस्य लक्षणं, वेदबोधित अनिष्टसाधनताकत्वम् अधर्मस्य लक्षणम् इत्येवं धर्माधर्मयोः लक्षणं समन्वयपूर्वकतया दलसार्थक्यपूर्वकतया च अत्र उक्तं व्याख्यातं च। अत्र स्थापयामः। नमस्कारः।